पयस्पति प्रतिसह सन्तु मह्यम् हरिः ओम पयः सस्तो समुद्भूतं मधुरामलं सुचित्रभं दध्यानीतमया देव स्नानार्थं प्रतिगृह्यताः ओम नमस्ते रुद्रमन्यवहौतो तैखवे नमः बाहुभ्यां मुदते नमः या ते रुद्रः शिवा तनुर्घोरा पापकासिनीः तयानस्तन्वासन्तमया गिरिसन्ताभिजागसिः यामे संगिरिसन्तहस्तेः दिवरक्षस्तवेः शिवां गिरित्रतां कुरुमाहिगंसिः पुरखं जगाः शिवेन वचसत्वा गिरे साक्षा वदामसेः ॐ जजाग्रतो दुर्मुदेति देवं तद् सुप्तस्याः तथैवेति दुरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु बोलिए शंकर भगवान की महेश्वर भगवान की ओम गंधर्वारांधराधस्याः नित्यपुष्टां करिष्मणेः ईश्वरे सर्वभूतानां त्वामहो हवे श्रियं महम् ओम हरिः ओम अक्षता ससुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्याय गृहाणं परमेश्वरः अक्षतं समर्पयामि ओम डिं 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 कदडिं बडिं बडमरूपाणो सदा यस्य विः फुं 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 कदसर्पजालहृदयं घं घं च घण्टारवहं बं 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 गतबं बबं बवहनं कारुण्यपुण्यात्परं भं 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 गतभं बबं भयनं ध्याये शिवं शङ्करम् ॐ यस्याग्रे त्राटत्राटदुतुटममलं ठण्टठण्टं तैलं तैलं दुतैलं कुकुकुकुकुखं खं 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 सखं दंसं दंसं दुडंसं दुहिडुहि चकितं भूपकं भूयनालहं ध्यायास्ते विप्रगाहे स्वसति सवरः पातु वा चन्द्रचूडः माल्यादिनि सुगन्धेने मालत्यादिनि विप्रभो मया